हरः ॐ नमस्ते रुद्रमन्यवौतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तेषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्याया तव तया नो रुद्रमृडय। या ते रुद्रशिवा तनोरघोरपापकाशिनी। तया नस्तनुवा शन्तमया गिरिशन्तविचाकशीः। यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवां गिरित्र तां कुरु माहि गंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाश्च वदामसि। यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहीगंश्च सर्वा आं जम्बयन् सर्वा आश्च यतु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागं रुद्रा अभितो दिक्षु श्रीतसहस्रशो वैशागं हेड ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयाति नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्चधन्वनस्तमुभयोरात्मीयोर्जां याश्च ते हस्त इषवः परात भगवो वप। अवतत्यधनुस्त्वगं सहस्राक्षशतेषु धे निशीरशल्यानामुखा। शिवो नः सुमना भव। विद्यं धनुः कपर्दिनो विशल्यो बाणवागम् उत। अनेशन्नशेषव आभूरस्य निसङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मय परिभुज। नमस्ते अस्त्वायुधायानातताय दृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मानुरक्तु विश्वतः। हतो ये इषुधिस्तवारे अस्मनिर्देहितम् इति प्रथमोऽनुवाकः।